मनस्तरस्त राजाजेव्यं भगं भक्षेत्याह भग प्रणेत भग सत्यराधः भगे मां धियमुदवदन्नः भग प्रणाजनय गभिरश्वे भग प्रणधन्ध्रवन्दस्याम उचेदाने भन्दाम उत प्रभेत्व उत मध्ये अन्हा घवान् सूर्यस्य वयं देवानागुंसुमतो स्याम भग एव भगवागुम् अस्तु देवाः तेन वयं भगवन्तः स्यामः तन्त्वा भग सर्वयज्ञ हवेमे स न भगपुरयेता भवेह सम भरायोषसो न मन्द दधिक्रावे वशुचये पदाय अर्वाचीनं वसुविधं भगन्नः रथमिवाश्वाजिन आवहन्तु अश्वावते गोमतेर्न उषसः वीरवते सदमक्षन्द भद्राः घृतन्दः नामेश्वतः प्रपेनः योऽयं वारस्वस्तिभिः सदा नः देवसु वामेतानि हवेगुंसि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रयच्छन्ति अग्निरेवेण गृहपतेनागुंसुमते स्वमावनस्पतेन रुद्रः पशूनां बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानाम् मित्रः सत्यानाम् वरुणो धर्मपतेनाम् एतदेव सर्वं भवते सवितात्वा प्रसवानागुंसुमतामिति हस्तं गृह्णाति प्रभूत्ये ये देवा देवसुवस्थे
स्याः यथा यजुर्देवै तद् महते क्षत्राय महताधिपत्याय महते जानराज्यायेत्याह आधिजमेवेदमाजास्ते स्वमराजा ब्राह्मणाः प्रणित्यन्नामराज्यमधायेत्याः राज्यमेवास्मिन् प्रतिदधाति विमिमे त्वा वयस्वते स्फुरन्दे इन्द्रस्वमं पिबत क्षेमास्तु नः श्रीवैवं भविरक्ताय स्वामि पुष्करिणे भजे रमया रममाणाय वेङ्कटेशाय गोविंदा
गोविंद हरि गोविंद केशव कृष्णा